ॐ श्रीगणेशाय नमः। ॐ श्रीगुरवे नमः। अथ श्रीशिवसहस्रनामस्तोत्रम्। ॐ स्थिरः स्थाणुः प्रभुर्भीमः प्रभुरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वोकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतो हरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शश्वत ध्रुवः शमशानवासी भगवान् खचरो गोचरोर्दनः अभिवेद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेश प्रच्छन्नः सर्वलोको प्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपाल अंतर्हितात्मा प्रसादो हयो गर्दभीः पवित्रं च महमश्चैव नियमो नियमाश्रितः सर्वकर्मा संभूतो आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहोपतिर्वरः अत्रित्यानमस्कर्ता मृगवानार्पणो नघः महातपा घोरतपा अदीनो दीनसाधकः संवत्सरो करो मंत्रः प्रमाणं परमं तपः योगी यज्ञो महाबीजो महारेता महाबलः सुवर्णरेतः सर्वज्ञः सुबीजो बीजवाहनः दशो बाहुस् निमिषो नीलकंठो उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वशः कामैव च मंत्रवित् परमो मंत्रः सर्वभावो करोहरः कमण्डलुधरो धन्वी बाणहस्तः कपालवान् अशोनी शतघ्नी खड्गी पट्टिशी चायुधी महान् सुरूपहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णिषि च सुवक्त्रश्च उदग्रो विनितस्तथा दीर्घश्च हरिकेशश्च सुतीर्थो कृष्ण एव च श्रीगालरूपः सिद्धार्थो मुण्डः सर्वो शुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्दपि ऊर्ध्वरेता ऊर्ध्वलिङ्गो ऊर्ध्वशायी नभस्थलः त्रिजटी चिरवासाश्च रुदः सेनापतिर्विभुः अहश्च रोणोत्तमश्चरस्तिग्मनुः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहो शार्दूलरूपश्च आर्द्रचर्माम्बरवृतः कालयोगी महानादः सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः सर्वानुर्मितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पाशो नित्यो गिरिरुहो नवः सहस्रहस्तो विजयो व्यवसायो हतेन्द्रिताः आधर्षणो दर्शनात्मा यज्ञः कामनाशकः यज्ञयागापहारी च सुसहो मध्यमस्तथा तेजपहारी बलः मुदितो अर्थो जितो वर गंभीरो घोष गंभीरो गंभीरो बलवाहनः न्याग्रोधरूप न्याग्रोधो वृक्षकर्णो स्थितिर्विभुः सुतीक्ष्णो दशनश्चैव महाकायो महाननः विश्वक्षेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हरियश्च सहायः कर्मकालवृत् विष्णु प्रसादितो यज्ञः समुद्रो बड़वामुखः हुतासनो सहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा यन्नो विजयकालवेत् ज्योतिषामयनं सिद्धि सर्वविग्रह एव च शिखी मुंडी जटी ज्वाली मूर्तिजो मूर्धगो बलि वैनवी पनवी ताली खली कालो कटंकटः नक्षत्रो विग्रहर्मोतिर्गुणो बुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगो मुखः
विमोचन सुशरणो हिरण्यो कवचोद्भवः मेढ्रियो बलचारी च महीचारी सुतस्तथा सर्वतुर्यो विनोदी च सर्वात्तद्परिग्रहः बैलरूपो गुहावासी गुहोमाली तरंगविद तिदशस्त्रीकालधृक्कर्म सर्वो बन्धविमोचनः बन्धन सत्त सुरेन्द्राणां युधिशत्रु विनाशनः शाङ्खप्रसाद दुर्वासः सर्वसाधु निषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो जग्गभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो मरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्चो विजयाक्षो विशारदः संग्रह निग्रहकर्ता सर्वचिरो निवासनः मुखो अमुखश्च देहश्च काहलिः सर्वकामदः सर्वकालो प्रसादश्च सुबलो बलरूपधृत् सर्वकामो वरश्चैव सर्वतः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति वशः खगः रौद्ररूपमसुरादित्यो बहुरश्मिः सुवर्चसिः वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशो करोकरः मुनिरात्मो निरालोको संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मदो मदनः काम हर्षस्थो अर्थो करो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थ सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपनो मृदुरव्ययः महासेनो विशाखश्च यष्टिभागो गवाम्पतिः वज्रहस्तश्च भीषकम्भी चमुस्तम्भन एव च वृत्तावृत्तो करस्तालो मधुर्मधुकलोचनः वाचस्पत्तो वाजसनो नित्यमाश्रितपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारविद ईशानो ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दी करो हरिः नंदी शरश्च नंदी च नंदनो नंदीवर्धनः भगोहारी निहंता च कालब्रह्मा पितामहः चतुर्मुखो महालिंगश्चारुलिंगस्तथैव च लिंगाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासो संकल्पश्च गौतमो अथ निशाकरः दम्भो हदम्भो वैदम्भो वशो वशो करः कलिः लोककर्ता पशुपतिर्महाकर्ता हनुषदः अक्षरं परमं ब्रह्मो बलवच्चक्र एव च नीतिर्ह नीतिः शुद्धात्मा शुद्धमान्नो गतागतः बहुप्रसादो सुस्वप्नो दर्पणोऽथो तमित्रजिद्वेदकारो मन्त्रकारो विद्वानो समरमर्दनः महामेघो निवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्चस्सी धूम्रकेतनः नीलस्तथाङ्गोलुब्धश्च शोभनो निरवग्रहः षष्टिदः षष्टिभावश्च भागिभागो करो लघुः उत्सङ्गश्च महङ्गश्च महागर्भो परायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामुद्रा महामात्रा महानेत्रो निशालयः महान्तको महाकर्णो महष्टश्च महाहनो महानासो महाकम्बुर्महाग्रीवो शंशानभाक् महावक्षा महोरस्को महान्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायोः पयोनिधिः महादन्तो महाद्रंष्टो महाजिह्वो महामुखः महानखो महारोमो महाकोशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो अस्नेहनश्चैव अजितश्च महामुनिः वृक्षाकरो वृक्षकेतुर्नलो वायुवाहनः गाण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशिष्यः सामासो ऋक्सहस्रामितेक्षणः
पदौ भुजो गुह्यो प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च विगमः सुदर्शनः उपोकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दीकरो भावः पुष्करः स्थपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कोलिश्च कालश्च मकरः कालपूजितः स गणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगुप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतो निषेवितः अश्रीमस्थो क्रियावस्थो विश्वकर्मो मतिर्वरः विशालो शाखस्थाम्रष्ठो हम्बुज्जालः सुनिश्चलः कपिलो कपिशः शुक्लो आयुश्चैवो परोत्परः गन्धर्वा हातितीर्थाक्षो सुविज्ञेयो सुशारदः पराशदायुधो देवो अनुकारी सुबान्धवः तुम्बवीनो महाक्रोधो ऊर्ध्वरेता जलेशयः उग्रो वंशो करो वंशो वंशनाः निन्दिताः सर्वाङ्गरूपमावि सुहृदः नीलो नलः बन्धनो बन्धकर्ता च सुबन्धनो विमोचनः समकारी सकमारीर्महाद्रंष्टो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करो धनः अमोरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्नः अनिलाभश्च चेकितानो हविस्तथा अजैकपाच्च कापाली त्रिशङ्कुरो जितः शिवः धन्वन्तरिर्धूम्रकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावो सर्वगो वायुर् आर्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णो विभावी च सर्वकामो गुणावः पद्मनाभो महागर्भश्चन्द्रो वक्त्रो नीलो नलः बलवांश्च प्रशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वशयो दर्भचारी सर्वेषां प्राणिनां पति देवदेवो सुखासक्तः सदसत्सर्वरत्नविद् कैलासो गिरिवासी च हिमवद्गिरिसंश्रय कुलहारी कुलकर्ता बहुवित्तो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रो रलोलश्चो महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दव्याकरणो तरः सिंहनादो सिंहदष्टो सिंहकः सिंहवाहनः प्रभावात्मा जगत्कालस्थालोको हितस्तरुः सारंगो नवचाक्राङ्गः केतुमाली सभावनः भूतालयो भूतकोटिरहोरात्रो मनिन्दितः बाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघो संयतो हर्षः भोजनः प्राणधारणः धृतिमान् मतिमान् दक्ष सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मो वसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टादि महाहर्षो जीवकामो जितेन्द्रियः गान्धरश्च सुवासश्च तपः शक्तो रतिर्नरः महागीतो महानित्यो हप्सरोगणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीयो आदेशः सर्वगन्धो सुखावः तोरणस्तारणः वातो पौरिधीपतिखेचराः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्यमात्मसहायश्च देवासुरो पतिः पतिः युक्तश्च युक्तबाहुश्च देवदेवी सुपर्वणः आषाढ़श्च सुषाढ़श्च ध्रुवो अथ हरिणो हरः वपुरामर्तमानेभ्यो वसुश्रेष्ठो महापतः क्षीरहारी विमर्शश्च सर्वलक्षणलक्षिताः अक्षश्च रथयोगी च सर्वयोगी महाबलः सामन्मायो असमन्मायो तीर्थदेवो महारथः निर्जीवो जीवनो मंत्रो सुभाक्षो बहुकर्कशः रत्नो प्रभूतरक्तांगो महान्नवो निपानवित् मूलं विशालः मृतो व्यक्तभक्तो स्तपोनिधिः आरोहणो
अधीरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगयुगो करो हरिः युगरूपो महारूपो महानागो हनुवदः न्यायनिर्वापनः पादः पण्डितः चलोपमः बहुमालो महामालः शशि हरसुलोचनः विस्तरो लवनः कुपस्त्रीयुगः सकलोदयः तिलोचनो विशनानाङ्गो मुनिविद्धो जटाधरः बिन्दुविसर्गः सुमुखः सरः सर्वायुधः सः निवेदनसुखाजातो सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानो सर्वकर्मणां मंत्रानो बहुलो वायु सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्व संहाननो महान् छत्रं सुछत्र विख्यातो लोको सर्वाश्रयक्रमः मुंडो विरूप विक्रीत दंडिकुंडी विकुर्वनः हरियक्षो ककुभो वज्री शतजिह्वो सहस्रपात् सहस्रमूर्धा देवेन्द्रो सर्वदेवो मयो गुरुः सहस्रबाहु सर्वांगः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठो कृष्णपिङ्गलः ब्रह्मदण्डो विनिर्माता शतग्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलद्भवः गावस्तिर्ब्रह्मविद्ब्रह्मी ब्रह्मविद् ब्राह्मणो गति अनन्तरूपनैकात्मा तिग्मते जहाँ स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्बातरो महामनोजवः चंदनी पद्मो नालाग्रह सूरभूत्तरनो नरः कन्निकारो महास्रग्गी नीलमौलिः पिनाकधित् उमापतिरुमाकान्त जाह्नवी धृगुमाधवः वरावराहुवरदो वरन्नः सुमहासनः महाप्रसाददमनो शत्रुधासेतु पिङ्गलः प्रीतात्मा परमात्मा च प्रयोगात्मा प्रधानोऽपि सर्वपार्श्वो मुखं त्रयक्ष सर्वसाधर्मो साधारणो वरः चराचरात्मा सुक्षात्मा अमृतो गो वृषेश्वरः साधश्रीर्वसुरादित्यो विवस्वान् सवितामृतः व्याघ्र सर्गः सुसंक्षेप्तो विस्तरः पर्यो नरः ऋतु संवत्सरो मासः पक्ष शंखा समापनः कलाकाष्ठा लवामात्रा मुहूर्ताः क्षपाजनः विश्वक्षेत्रं प्रजाबीजं लिंगमाद्दस्तु निर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः सर्गदारं प्रजाद्दारं मोक्षदारं त्रिविष्टपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकोः परागतिः देवासुरो विनिर्माता देवासुरो परायणः देवासुरो गुरुर्देवो देवासुरो नमस्कृतः देवासुरो महामात्रो देवासुरो गणाश्रयः देवासुरो गणाध्यक्षो देवासुरो गणाग्रणी देवातिदेव देवर्षिर्देवासुरो वरप्रद देवासुरेश्वरो विश्व देवासुरो महेश्वरः सर्वदेवो मयोचिन्तो देवतात्मा आत्मसंभवः उद्भित्रिविक्रमो वैद्यो विरजो निरजो मरः ईडयो हस्तिश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो अग्रवरः सूक्ष्म सर्वदेवस्तपोमयः सुयुक्तः शवनवज्री प्रासानां प्रभवव्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गिशृङ्गप्रियबभ्रू राजराजो निरामयः अभिरामो सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थो सिद्धभूतार्थो अचिन्तः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्तो तेजाश्च श्रीमान् श्रीवर्धनो जगत् श्रीमान् श्रीवर्धनो जगत् ओम नमो श्रीमान् श्रीवर्धनो जगत् ओम नमो श्रीमान् श्रीवर्धनो जगत् ओम नमो अथ श्री शिवसहस्रनाम स्तोत्रम संपूर्णम ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्।